നമസ്കാരം എല്ലാ തിന്മകളെയും ഇല്ലാതാക്കി സന്തോഷവും സമാധാനവും നൽകി എല്ലാ ആപത്തുകളിൽ നിന്നും തൻ്റെ ഭക്തരെ രക്ഷിക്കുന്ന ഭഗവതിയാണ് ഭദ്രകാളി ഈ മന്ത്രം നിത്യവും ജപിക്കുന്ന ഭക്തന് ജീവിതത്തിൽ ഒരു വിഷമതകളും ഉണ്ടാവാതെ ഭഗവതി കാത്തു സംരക്ഷിക്കും നമുക്ക് മന്ത്രം കേൾക്കാം ജ്വാലകരാളമത്യുഗ്രം त्रिशूलं पादमोर्भीदिर्भद्रकाली नमोऽस्तु दे ॐ नमस्त्रैलोक्यजननि नमस्त्रैलोक्यवासिनि संरक्ष मां महाकाली जगदानन्ददायिनी ॐ ह्रीं भं भद्रकाळ्यै नमः ज्वालकराळमत्युग्रं महिषासुरसूदनं त्रिशूलं पादमोर्भीदिर्भद्रकाली नमोऽस्तु दे ॐ नमस्त्रैलोक्यजननि नमस्त्रैलोक्यवासिनि संरक्ष मां महाकाली जगदानन्ददायिनि ॐ ह्री ं भद्रकाल्यै नम ज्वालकराळमत्युग्रं महिषासुरसूदनं त्रिशूलं पादमोर्भीदिर्भद्रकाली नमोऽस्तु ते ॐ नमस्त्रैलोक्यजननि नमस्त्रैलोक्यवासिनि संरक्ष मां महाकाली जगदानन्ददायिनी ॐ ह्रीं भं भद्रकाल्ये नम ज्वालकराळमत्युग्रं महिषासुरसूदनं त्रिशूलं पादमोर्भीदिर्भद्रकाळी नमोऽस्तु ते ॐ नमस्त्रैलोक्यजननि नमस्त्रैलोक्यवासिनि संरक्ष मां महाकाळी जगदानन्ददायिनि ॐ ह्रीं भं भद्रकाळ्यै नम ज्वालकराळमत्युग्रं महिषासुरसूदनं त्रिशूलं पादमोर्भीदिर् भद्रकाली नमोऽस्तु दे ॐ नमस्त्रैलोक्यजननि नमस्त्रैलोक्यवासिनि संरक्ष मां महाकाली जगदानन्ददायिनि ॐ ह्रीं भं भद्रकाळ्यै नमः ज्वालकराळमत्युग्रम् महिषासुरसूदनं त्रिशूलं पादमोर्भीदिर्भद्रकाली नमोऽस्तु ते ॐ नमस्त्रैलोक्यजननि नमस्त्रैलोक्यवासिनि संरक्ष मां महाकाली जगदानन्ददायिनि ओ भद्रकाल्यै नम ज्वालकराळमत्युग्रं महिषासुरसूदनं त्रिशूलं पादमोर्भीदिर्भद्रकाली नमोऽस्तु दे ॐ नमस्त्रैलोक्यजननि नमस्त्रैलोक्यवासिनि संरक्ष मां महाकाली जगदानन्ददायिनी ॐ ह्रीं भं भद्रकाल्यै नमः ज्वालकराळमत्युग्रं महिषासुरसूदनं त्रिशूलं पादमोर्भीदिर्भद्रकाळी नमोऽस्तु ते ॐ नमस्त्रैलोक्यजननी नमस्त्रैलोक्यवासिनि संरक्ष मां महाकाली जगदानन्ददायिनी ॐ ह्रीं भं भद्रकाल्यै नम ज्वालकराळमत्युग्रं महिषासुरसूदनं त्रिशूलं पादमोर्भीदिर् भद्रकाली नमोऽस्तु ते ॐ नमस्त्रैलोक्यजननि नमस्त्रैलोक्यवासिनि संरक्ष मां महाकाली जगदानन्ददायिनी ॐ ह्रीं भं भद्रकाल्यै नमः